हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 38तमं दिनम्। इदानीम् अग्रे वयम् उदाहरणानि पश्यामः। तत्र एकं स्मर्तव्यम्। इतः आरभ्य यानि उदाहरणानि वयं पश्यामः प्रायशः अत्र अयम् एकः एव सन्धिः तत्र भवति इति न चिन्तनीयम्। प्रायशः उदाहरणेषु क्वचित् सन्धिप्रक्रियायां मध्ये कुत्रचित् स्तोः श्चुनाश्चुः इत्यस्य प्रयोगः कृतः वर्तेत। अतः वयं सन्धिप्रक्रियां सम्पूर्णां प्रक्रियां वयं पठामः। अत्र अहं किं चिन्तयामि, यद्यपि वयं अन्यानि हल् सन्धिकार्याणि अस्माभिः न दृष्टानि, तथापि वयं पूर्वस्मिन् स्तरे सन्धिकार्याणि वयं पठितवन्तः इति आधारीकृत्य अहं सम्पूर्णां सन्धिप्रक्रियाम् अथवा वयं पठामः इदानीं। परन्तु तत्र सन्धिप्रक्रियायां यत्र स्तोः श्चुनाश्चुः अथवा तत्सूत्रप्रसङ्गः यत्र भवति इत्यपि वयं ज्ञास्यामः। अतः अत्र यदि सन्धिप्रक्रिया सम्पूर्णा पठनीया इति यत्र भवति, तदानीं तत्र सन्धिक्रमः अपि अस्माभिः ज्ञातव्यः। अस्माभिः पूर्वमेव दृष्टमपि यत् अत्र कस्मिन् क्रमे हल् सन्धिः भवति इति दृष्टं। चष्ट्वसन्धिः, ष्टुत्व एवं क्रमः अस्ति इति दृष्टवन्तः। अतः तस्मिन् क्रमे एव इतः परं यत्किमपि हल् सन्धिकार्यं भवतु तत्सर्वं तस्मिन्नेव क्रमे वयं करिष्यामः। तत् वयं कथं कुर्मः इति चेत् एवं वयम् एकाम् आवलिं लिखामः। तत्र क्रमशः सन्धिकार्याणि लिखामः। जष्ट्व, पदान्तजष्ट्वं, श्चुत्वं, ष्टुत्वं, अनुनासिकसन्धिः, पुनः अपदान्तजष्ट्वं, चर्त्वं, पूर्वसवर्णसन्धिः, परसवर्णसन्धिः, चत्वं, लोपः। अत्र प्रकरणनामानि एव लिखितानि, परन्तु तत्र अन्ते पुनः प्रायशः अनेकानि सूत्राणि अपि भवन्ति। तदिदानीं मास्तु। इदानीं प्रकरणनामानि लिखामः। अत्र यदि हल् सन्धिं कर्तुं आरभामहे तदानीम् अस्मिन्नेव क्रमे वयं सन्धिकार्याणि कुर्मः। अस्तु, इदानीं प्रथमम् उदाहरणमेकं पश्यामः। स्तोः श्चुनाश्चुः इत्यस्य अत्र रामस् प्लस् चेते इति एकं प्रथमम् उदाहरणम् अस्माकं लघुसिद्धान्तकौमुद्याम् अस्ति। अत्र रामः शेते इति वाक्यप्रयोगः। तत्र विसर्गसन्धिप्रकरणं वयं न अधीतवन्तः, परन्तु तत्र विसर्गस्य स्थाने सकारः अस्ति इति चिन्तयामः इदानीं। परन्तु तत्र सकारः कथं भवति इत्येतत् अस्मिन् क्रमे अस्मिन् स्तरे न आवश्यकम्। इदानीं तत्र विसर्गस्य स्थाने सकारः अस्ति इति चिन्तयन्तु। अतः रामस् शेते इति स्थितिः तत्र। ततः वयम् आरम्भं कुर्मः। तत्र प्रथमं जष्ट्वं भवति वा? तत्र जष्ट्वं न भवति। तत्र प्रायशः यदि झलां जशोते इत्येतत् सूत्रं पश्यन्ति चेत् यद्यपि सकारः तत्र गृहीतः, तत्र सकारस्य अग्रे ऋत्वं भवति इति कारणेन तत्र जष्ट्वं न भवति। यदि नाट् अप्लिकेबल् इत्येव अस्माभिः दत्तं तत्र। अतः तत्र जष्ट्वकार्यं न भवति। तर्हि श्चुत्वं भवति वा? आम्, स्तोः श्चुनाश्चुः इत्यनेन तत्र श्चुत्वं भवति। कथं? तत्र सकारः अस्ति, सः स्तुवर्णः। ततः परं शकारः अस्ति, सः तु श्चुवर्णः। अतः तत्र मध्ये संहिता अस्ति। अतः स्तोः श्चुः भवति। अतः तत्र सकारस्य यथासङ्ख्यम् इत्यनेन शकारादेशः भवति। अतः रामश् प्लस् शेते। ततः परं ष्टुत्वं भवति वा? न। अनुनासिकसन्धिः भवति, अतः अनुनासिकवर्णः नास्ति, न भवति। जष्ट्वं भवति वा? अत्र अपदान्तजष्ट्वम्, अत्र अपदान्तस्य प्रसङ्गः एव नास्ति, त्यजामः। चर्त्वं भवति वा? नैव। पुनः पूर्वसवर्णः, परसवर्णः, चत्वं, लोपः न भवति। अतः रामश्चेते इति तत् रूपम् अन्ते सिद्ध्यति। तथा वयम् अग्रिमम् उदाहरणमपि एकं पश्यामः। अत्र रामः चिनोति
तत्र विसर्गस्य स्थाने सकारादेशः भवति। अतः रामस् चिनोति इति स्थितिः। तत्र पुनः जष्ट्वं न भवति, पुनः तत्र श्चुत्वं भवति। सकारस्य शकारादेशः रामश् प्लस् चिनोति, रामश्चिनोति, तत्र एवं रूपं भवति। एतदपि लघुसिद्धान्तकौमुद्याः उदाहरणम्। अग्रे सत् प्लस् चित्। अत्र पश्यन्तु, अत्र सत् इति प्रातिपदिकं, सत् चित् इति स्थितिः। तत्र जष्ट्वं पदान्तजष्ट्वं भवति, तेन सत् इति एकं पदं, चित् इति एकं पदम्। अत्र सत् इत्यत्र तकारः पदस्य अन्ते वर्तते, झल् वर्णः पदस्य अन्ते वर्तते, अतः तस्य जष्ट्वं भवति, अतः सद् प्लस् चित्। पुनः तत्र च्युत्वं भवति। कथं? तत्र दकारः अस्ति, दकारः स्तुवर्णः, ततः परं स्चुवर्णः चकारः अस्ति। अनयोः संहितायां तत्र दकारस्य जकारादेशः भवति। यथासङ्ख्यम् इत्यनेन च्युत्वे कृते तत्र दकारस्य जकारादेशः भवति, अतः सज् चित् इति भवति। पुनः तत्र ष्टुत्वं न भवति, अनुनासिकसन्धिः न भवति, पुनः जष्ट्वसन्धिः अपदान्तजष्ट्वप्रसङ्गः अपि नास्ति। ततः परं चर्त्वं तत्र भवति। तत्र चर्त्वं किमर्थं भवति? अत्र प्रायशः भवन्तः पूर्वस्मिन् स्तरे पठितवन्तः, अतः अहम् अत्र न स्पृशामि, परन्तु अत्र चर्त्वं भवति। परन्तु यदि वयं चर्त्वसन्धिं पठामः तत्र सूत्रसहितं पठामः। अत्र अधुना तु तत्र चर्त्वं भवति। किमर्थं? तत्र कर्कशव्यञ्जनम् अग्रे अस्ति इति पठितवन्तः, तेन कारणेन तत्र चर्त्वं भवति, अतः सच् चित् इति भवति, पुनः सच्चेत् इति रूपम्। अस्तु, प्रायशः अस्माभिः पूर्वस्मिन् स्तरे एतादृशं प्रक्रिया कृता स्यात्। कथं? सत् सत् चित् इत्यत्र तत्र तकारः अस्ति स्तुवर्णः, चकारः अस्ति श्चुवर्णः, अतः श्चुत्वं साक्षात् वयं कुर्मः। तकारस्य स्थाने चकारं कृत्वा सच्चित् इति वयं साक्षात् लिखामः, परन्तु शास्त्ररीत्या तथा नास्ति, क्रमशः एतादृशमेव भवति। प्रथमं पदान्तजष्ट्वं, ततः परं श्चुत्वं, ततः परं चर्त्वम्, अतः अन्ते सच्चित् इति भवति। अतः तत्र सोपानत्रयं भवति, एकं सोपानं नास्ति। अस्तु, अग्रिमम् उदाहरणमेकं पश्यामः। अत्र शार्गिन् इति शार्गिन् प्लस् जय इति स्थितिः। तत्र पुनः नकारः अस्ति, नकारः स्तुवर्णः, ततः परं जकारः श्चुवर्णः। अनयोः संहितायां नकारस्य यथासङ्ख्यम् इत्यनेन ञकारादेशे कृते सार्गिञ्जयः, अत्र सार्गिञ्जयः इति रूपं भवति अन्ते। अस्तु, अग्रे पुनः सः एव क्रमः। अन्यानि उदाहरणानि वयं पश्यामः तस्मिन्नेव क्रमे। तत्र तत् शेते इत्यत्र तत् इति प्रातिपदिकं। तत्र पुनः तत्र पदान्ते झल् वर्णः वर्तते, तेन पदान्तजष्ट्वं भवति। अत्र यथा पूर्वम् उक्तं तथा तत्र पूर्वमेव तत्र दकारः अस्ति, पुनः तत् कार्यं पुनः अवश्यं तत्र भवति। पुनः तत्र झलां जशोन्ते इत्येतत् सूत्रं तत्र प्रवर्तते। पुनः दकारस्य दकारः एव आदेशः भवति, अतः तत् शेते इति रूपं। पुनः तत्र श्चुत्वसन्धिः भवति, पुनः दकारस्य जकारादेशः भवति, पुनः तज् शेते, पुनः तत्र अष्टुत्वम्, अनुनासिकसन्धिः, पुनः अपदान्तजष्ट्वम्, एतत् सर्वं न भवति। ततः परं चर्त्वं भवति, तत्र जकारस्य चकारादेशः भवति, अतः तत् शेते इति रूपं। पुनः तत्र पूर्वसवर्णः परसवर्णः एतत् सर्वं न भवति, पुनः अग्रे चत्वं भवति। अत्र शकारस्य स्थाने चकारः भवितुम् अर्हति, अतः तच् छेते इति रूपम्। अत्र एतत् चत्वकार्यं तु तत्र वैकल्पिकं वर्तते इति कारणेन तच्छेते अथवा तच्छेते एवं रूपद्वयं भवति, अतः तच्छेते तच्छेते एवं रूपद्वयं तत्र भवति। अत्र चत्वम् अस्माभिः इदानीं न पठितं, परन्तु तत्र कोविदस्तरे तथा गीतप्रवेशे
स्तरे तत् अस्माभिः पठितमिति मत्वा भवन्तः जानन्ति इति मत्वा अत्र उदाहरणानि दत्तानि। अत्र अस्यां प्रक्रियायाम् अत्रैव अस्य सूत्रस्य उदाहरणम् अतः यथा उक्तं प्रक्रियायां मध्ये कुत्रचित् तत्र सन्धिकार्यस्य उदाहरणं भवति इति उक्तं खलु, एतदेव तत्र उदाहरणम्। अत्र मध्ये तत्र शुत्वं भवति, ततः परं ततः पूर्वमपि कानिचन अन्यानि सन्धिकार्याणि भवन्ति। इदानीम् अग्रिमम् उदाहरणं तत् चलति, तत्र पुनः जष्टुम् अवश्यं भवति, पुनः तत्र शुत्वं भवति, दकारस्य जकारः, पुनः तत्र चर्त्वं जकारस्य चकारः, तच् प्लस् चलति, पुनः तत्र चत्वं न भवति यतः शकारस्य अभावः, अतः तत्र तच्चलति इति रूपं, तत्र एकमेव रूपं। पुनः अग्रिमम् उदाहरणं तद् प्लस् जगाम। अत्र पश्यामः चेत् तद् प्लस् जगाम, तत्र पुनः पदान्तजष्टुं भवति, ततः परं शुत्वं भवति, ततः परं चर्त्वं न भवति, साक्षात् तत्र तज्जगाम इति रूपम्। अग्रिमम् उदाहरणं पश्यामः। अत्र तत् प्लस् ञकारः, अत्र तत् प्लस् ञकारः पुनः तत्र पदान्तजष्टुं भवति, ततः परं दकारस्य जकारादेशः भवति स्तोः श्चुनाश्चुः इत्यनेन, पुनः तत्र अनुनासिकसन्धिः भवति, यत्र यत्र अनुनासिकवर्णः भवति तत्र पूर्ववर्णस्य अपि अनुनासिकत्वं भवति इति कश्चन नियमः अस्माभिः पठितम्। अतः तत्र जकारस्य पञ्चमः वर्णः ञकारः तत्र आदेशः भवति, पुनः अयं नियमः अपि वैकल्पिकः नियमः, अतः रूपद्वयं भवति, तज् प्लस् ञकारः तञ्ञकारः अथवा तञ् प्लस् ञकारः तञ्ञकारः, एवं तत्र रूपद्वयं तत्र भवति। अस्तु, अग्रे चरामः। तर्हि इतोपि कानिचन उदाहरणानि वयं पश्यामः। इदानीं मस्जति इति स्थितिः, तत्र कथं तत्र मस्जति इति भवति न चिन्तनीयं, तत्र मस्जिति धातुः तत्र तिप् प्रत्ययः भवति, तेन मस्जतिः इति आरम्भस्थितिः, तत्र पदान्तजष्टु न भवति। अत्र मस्जति इति तिङन्तरूपनिर्माणे इयं प्रक्रिया भवति, अतः अत्र तिङन्तयोजनात् परं यद्भवति तत्रैव पदान्तत्वं भवति, अतः अत्र पदस्य मध्ये अथवा पदस्य अन्ते झल् वर्णः नास्ति, अतः पदान्तजष्टुवस्य आवश्यकता प्रसङ्गः नास्ति अत्र। ततः परं शुत्वं भवति, कथं भवति, अत्र सकारः अस्ति स्तुवर्णः, ततः परं चकारः शुवर्णः, अतः सकारस्य शकारादेशः भवति, अतः मस्जति इति रूपम्। पुनः इदानीं पश्यन्ति चेत् तत्र इतः परं तत्र ष्टुत्वं न भवति, अनुनासिकसन्धिः न भवति, पुनः झलां झषि इत्येतत् अपदान्तजष्ट्वसूत्रं वयं दृष्टवन्तः, तेन शकारस्य जकारादेशः भवति, तत्र शकारः झल् वर्णः, अतः तस्य पुनः जश् आदेशः भवति चेत् तत्र स्थानसाम्यात् तत्र शकारः चकारः चकारः जकारः झकारः एतेषां वर्णानां जकारादेशः वर्णतृतीयः अथवा वर्गतृतीयः तत्र आदेशः भवति, तेन मज्जति इति रूपं। पुनः ततः परं तत्र अन्यत् किमपि कार्यं न भवति, तेन साक्षात् मज्जति इति अन्तिमं रूपं भवति। तथा अग्रिमम् उदाहरणम्, अत्र सन् प्लस् शम्भु इति स्थितिः, तत्र पुनः अन्यः कश्चन नियमः अस्ति, तेन तत्र तुगागमः भवति। अत्र तुगागमविधानमपि अस्माकं पाठ्यक्रमे अस्ति, अत्र लघुसिद्धान्तकौमुदी पाठ्यक्रमे हल् सन्धिप्रकरणे तुगागमः अपि भवति, परन्तु इदानीं नास्ति, प्रायशः अन्ते अग्रे भविष्यति। परन्तु अत्रापि ष्टुत्वं भवति इति ज्ञापयितुम् अथवा ज्ञातुम् अत्र इयं प्रक्रिया वर्तते। अतः अत्र तुगागमः भवति, तुगागमे तकारः एव अवशिष्यते, अतः तकारः मध्ये भवति, सन्
प्लस् तकारः प्लस् शम्भु इति स्थितिः। ततः परं तत्र जष्टुवं न भवति, यतः तत्र पदान्ते सन् इत्यस्य अन्ते तथा शम्भु इत्यस्य अन्ते झल् वर्णः नास्ति, अतः तत्र पदान्तजष्टुं न भवति। ततः परं श्रुत्वं भवति। श्रुत्वं कथं भवति? अत्र तकारः अपि स्तुवर्णः, नकारः अपि स्तुवर्णः, अतः प्रथमं तकारस्य चकारादेशः भवति श्चुत्वे, अतः चकारः शम्भु इति भवति। पुनः नकारः अपि स्तुवर्णः। इदानीं तस्मात् परम् अत्र चकारः अस्ति। इदानीं प्रथमं तकारस्य चुत्वं भवति, ततः परं तत्र नकारः स्तुवर्णः श्चुवर्णात् परम् अस्ति इति कारणेन नकारस्य अपि श्चुत्वं भवति, तेन ञकारः आदेशः भवति। अतः सञ् प्लस् चकारः प्लस् शम्भु इति स्थितिः। तत्र पुनः सकारः पुनः ञकारात् परम् अस्ति, ञकारः श्चुवर्णः इति न चिन्तनीयं, यतः तत्र सकारात् परम् अकारः अस्ति, साक्षात् तत् सकारात् परं ञकारः नास्ति, तत्र मध्ये अकारः अस्ति, अतः सकारस्य श्चुत्वं न भवति। अतः सञ् प्लस् चकार प्लस् शम्भु इति स्थितिः। पुनः तत्र छत्वस्य अवकाशः तत्र भवति, अतः शम्भु इत्यत्र शकारस्य छत्वं विकल्पेन भवति। अतः अत्र न परिवर्तितम्, अत्रापि तादृशमेव भवति, अत्र नकारः न भवति, ञकारः, अत्र तकारस्य चकारः भवति, इट्स् अ टैपिङ्ग् मिस्टेक्। सो अतः अत्र चकारः विकल्पेन भवति, तेन तत्र रूपद्वयं भवति। एकं तु सञ्छम्भु तथा सञ्छम्पु, छम्पु इति रूपद्वयं तत्र भवति। अस्तु, अग्रे पश्यामः अग्रिमम् उदाहरणं। पुनः तत्र म्लेच् इति कश्चन धातुः, तत्र अनीयर् प्रत्ययः भवति। म्लेच् धातुः अनीयर् प्रत्यये कृते तत्र मध्ये तत्र तुगागमः पुनः भवति। पुनः तुगागमः मध्ये भवति। अत्र पदान्ते पदमेव नास्ति, अत्र यत्र अनीयर् प्रत्ययः भवति ततः परं यदि सुप्रत्ययः भवति तदानीमेव पदत्वं भवति, अत्र पदत्वं नास्ति, अतः जष्टुवस्य प्रसङ्गः नास्ति। पुनः श्चुत्वं भवति, तत्र तकारस्य चकारादेशः भवति, यथा अत्र तकारस्य चकारादेशः तथा अत्रापि तकारस्य चकारादेशः भवति। ततः परं तत्र अन्यानि कान्यपि कार्याणि न भवन्ति, साक्षात् म्लेच्छनीय इति रूपं भवति अन्ते। नमस्ते महोदय। नमस्ते। म्ले च अत्र किं सूत्रं भवति महोदय? तत्र दीर्घात् इति कश्चन किञ्चित् सूत्रमस्ति, तेन तत्र तुगागमः भवति। वयम् अग्रे पठिष्यामः। सो वी आर् गोइङ्ग् टु स्टडी दिस् तुगागम इन् द सेपरेट्लि नेक्स्ट् द अपकमिङ्ग् लेसन्स् विल् स्टडी दट्। अस्तु अस्तु, धन्यवादः। अग्रे पुनः कानिचन उदाहरणानि वयं पश्यामः। पुनः अत्र विद्वान् शेते इत्यत्र नकारस्य श्चुत्वं भवति, अतः विद्वान् शेते, अतः विद्वान् शेते इति रूपम्, अन्तिमं रूपं। दिस् इस् सरला प्रक्रिया। पुनः विद्वान् जगाम इत्यत्रापि नकारस्य ञकारादेशः, विद्वान् जगाम, विद्वान् जगाम इति रूपं। पुनः विद्वान् ञकारः इत्यत्रापि नकारस्य ञकारादेशः, अतः ञकारद्वयं तत्र भवति, अतः विद्वान्यकारः इति रूपं भवति। सो एतत् स्पष्टम् इति अहं चिन्तयामि एतावत्पर्यन्तम्। अग्रे पुनः कानिचन उदाहरणानि। अत्र एतावत्पर्यन्तं यानि उदाहरणानि दृष्टानि तत्र सर्वत्र स्तुवर्णः आदिः भवति, ततः परं श्चुवर्णः भवति। इतः परं यत्र श्चुवर्णः आदौ भवति ततः परं यत्र स्तुवर्णः भवति, तादृशानि उदाहरणानि इतः परं पश्यामः। अत्र पश्यामः चेत् याच्
प्लस् न इति स्थितिः। तत्र याच् न इति कश्चन प्रत्ययः, अतः अत्र पदत्वं नास्ति, अतः पदान्तजष्ट्वं न भवति। पुनः चकारात् परं नकारः वर्तते, नकारः स्तुवर्णः, चकारः श्चुवर्णः, अतः नकारस्य ञकारादेशः भवति। याच् ञा, अतः याच् ञा इत्येव रूपं भवति। ततः परं तत्र सन्धिकार्याणि अन्यानि न भवन्ति। पुनः यज् इति धातुः न इति कश्चन प्रत्ययः, अत्र पुनः पदत्वं नास्ति, सुप्रत्ययात् परमेव तत्र पदत्वं भवति, अतः पदान्तजष्ट्वं न भवति, अतः श्चुत्वसन्धिः भवति, अतः तत्र नकारस्य ञकारादेशः, अतः चकारः ततः परं ञकारः भवति, अतः यज्ञः इति रूपम्। अस्तु, एतद् उदाहरणद्वयमेव तत्र दृश्यते। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।